हरिः ॐ मायाशुः शिशानो वृषभो न भीमो घनाघनः सोवर्षरिखणीनां मा सङ्क्रन्दनो निमिक एकवीरः शतगुंसेना अजयसाकमिन्द्रः सङ्क्रन्दने निमिखेन जिष्णुना जुत्कारेण दुःशवनेन जिष्णुना तदिन्दर्णेन जयता साहध्वञ्जुधो नर इकुहस्तेन विसृ शयुकुहस्तेः शनिखाङ्गिर्व्यसे संसृष्टा सयुध इन्द्रो गणेन सगुंसिसाजि सोमपा बाहु सद्युग्रधन्वा प्रतिहिताभिरस्ता बृहस्पते परिदीया रथेन रक्षोहामित्रा अपबाधमानः प्रभञ्जन्सेनाः प्रमिडो जुधा जयन्नस्मा कमेद्यवितारथानां बालाभिज्ञायस्तवीरः प्रवीरः साहस्वान्वाजी सहमान उग्रः अभिवीरो अभिसत्वा सहोजा जैत्रमिन्द्रथमातिष्ठ गोविता गोत्रविदङ्गोविदं वज्रबाहुञ्जयन्तमजमप्रमीडन्तमोजसा इमगं सजाता अनुवीरायध्वमिन्द्रगं सखायो अनुसगं रवध्वम् अभिगोत्राणि सहसा गहमानोदयो वीरः सत्यमान्युरिन्द्रः दुश्यवनः पृतनाखाडयुध्योऽस्माकगुंसेन आवतु प्रायुसो इन्द्र आशन्नेत बृहस्पति दक्षिणा जिज्ञः पुर एतु सोमः देवसेनानाम् अभिभञ्जतीनां जयन्तीनां मरुतो जन्तग्रह्म इन्द्रस्य विष्णो वरुणस्य राज्ञा आदित्यानां मरुतगं श्रद्धा उग्रह्म महामनशम्भुवनस्य वानङ्गोखो देवानां जयतामुदस्ताता उद्धारिखाया मघवन्नायुधान्युसत्वानां मामकानां मनागुंसि उद्विद्रहन्वाजिनां वाजिनान्युद्रथानन् जयता जन्तु गोखाः अस्माकमिन्द्रः शामृते खुद्वजे खुस्माकञ्जा अवस्था जयन्तु अस्माकं वीरा उत्तरे भवन्तस्मा उदेव अवताहवेखु अमीखाञ्चित्तं प्रतिलोभयन्ति गृह्णान् परे परेहि आविप्रेहि निद्धसु शोकैरन्धेन मित्रास्तमसा सचन्ताम् अवसृष्टा परापतसर्भ्यो ब्रह्मा शग्गंसिते गच्छान् विपद्यमामि खाङ्खाञ्छानो शिखः प्रेता जयता नर इन्द्रो वः शर्म जच्छतु उग्रावः सन्तु बाह ओन दृह्या जथा शथा असौ जाशेनामरुतः परेखामभ्यैति न ओजसा स्पर्धमान ताङ्गूहततमशापभ्रचे न जथामि अन्यो अन्यनञ्जनान जत्रावाणः शाम्पतन्ति कुमा राब्बिशिखा इव तन्न इन्द्रो बृहस्पतिरदितिः शर्म जच्छतो विश्वाहा शर्म जच्छतो मर्माणिते वर्मणाक्षादया मिषोमस्त्वा राजामृतेनानुवस्ताम् उरोर्बरीयोर्वरुणस्ते क्रीडोतु जयन्तन्त्वा नु देवा मदन्तु। हरिः ॐ मा नमस्ते रुद्रमन्यव उतोतैखवे नमः बाहुव्यामुतते नमः जाते रुद्रा शिवा तनूरघोरा पापकाशिनि तया नस्तन्वाशन्तमया गिरिसन्तामि चाकशीः जामि खुङ्गिरिशान्तहस्ते बिभर्खस्तवे शिवाङ्गिरित्रातां कुरु माहि गुंसीः अर्तयाम्या यथा नः अद्याओचदधिवक्ता प्रथमो दैव्योऽभिकाका अहिश्च सर्वाञ्जम्भयन् सर्वातु धान्यो। धराचिः पराशुवा असौजस्ताम्रो अरुण उत बभ्रुः सुमङ्गलाः ये चैनगुं रुद्रा अभितो दिक्षुश्रिताः सहस्रशो वैखागुं हेड ईमहे असौजो वसर्पतनी नगरीयो विलोहिताः उतैनङ्गोपा आदृष्टन्नादिसरन्नुदहार्जः सादिष्टो मीडयार्तिनः नमोऽस्तु नीनग्रीवाय सहस्राक्षाय मेढुके अथो जे अस्य सत्त्वनो हन्तेभ्यो करन्नमः प्रमुञ्च धन्वार्त्नमुभयोरात्न्यो जाम्म दास्यते हस्तैखवः पराता भगवो वप विजयन्धनुः कपर्दिनो विशल्यो बाडवा उता अनेशन्नस्याजा इखव आभूरस्या निखाङ्गदिः जाते हेतिर्मीढुष्टमहस्ते बभूवते धनुः तयास्माद्वीरक्तुविश्वतः परिभुजा ते धन्वनो हेतिग्विश्वतः अथो ज इदिस्ताद्वान्निदेहितम् आवतत्याधानुष्टवग्गं सहस्राक्षसते गुके निसिञ्जशल्यान मुखा शिवो नः सुमना भव नमस्त आयुधाय तताय जिष्णवे उभाभ्यां मुतते नमो बाहुभ्यां तव धन्वने मानो महन्तमुतमानो अर्भकं मान उच्छन्तमुतमा न उच्छितं मा मानो वदिः पितरं मोतमातरं नानः प्रियास्तन्नो रुद्रारीरिखः नानस्तोकेतनये मान आयुखिमानो गोकुमानो अश्वे कुरीरिखः आनो वीरानुद्रभाविनोऽबधि रेहामिघ्वन्तः सादामित्वा हवामहे। हरिः ॐ मा वाजश्च मे प्रसवश्च मे प्रयतिश्च मे प्रसितिश्च मे धीतिश्च मे क्रतुश्च मे स्वरश्च मे श्लोकश्च मे स्रवश्च मे ज्योतिश्च मे स्वश्च मे जज्ञेन कल्पन्तां प्राणश्च मे पानश्च मे व्यानश्च मे सुश्च मे चित्तञ्च म आधितञ्च मे वाक्च मे मनुश्च मे चक्षुष मे श्रोत्रञ्च मदच्छश्च मे बलञ्च मे जज्ञेन कल्पन्तां ओजश्च मे सहश्च म आत्मा च मे तनुश्च मे शर्म च मे वर्म च मे गानि च मे स्थीनि च मे परोगुंखि च मे शरीराणि च म आयुश्च मे जरा च मे जज्ञेन कल्पन्तां ज्यैष्ठ्यञ्च म आधिपत्यञ्च मे मन्युश्च मे भामश्च मे मश्च मे भश्च मे जेमा च मे महिमा च मे बरिमा च मे प्रतिमा च मे बार्हिमा च मे द्राधिमा च मे वृद्धञ्च मे वृद्धिश्च मे जज्ञेन कल्पन्तां मा सत्यञ्च मे श्रद्धा च मे जगच्च मे धनञ्च मे विश्वञ्च मे महश्च मे क्रीडा च मे मोदश्च मे जातञ्च मे जानिह्यमाणञ्च मे सुकृतञ्च मे जज्ञेन कल्पन्तां मा ऋतञ्च मे मृतञ्च मे यक्ष्मञ्च मे नामयमञ्च मे जीवातुश्च मे दीर्घायुत्वञ्च मे नमित्रञ्च मे भयश्च मे सुखा च मे शयनञ्च मे सुदीनञ्च मे जज्ञेन कल्पन्तां मा जन्ता च मे धर्ता च मे क्षेमश्च मे धृतिश्च मे विश्वञ्च मे महश्च मे संवीच्च मे ज्ञात्रञ्च मे सुश्च मे रसुश्च मे शिरञ्च मे लयञ्च मे जज्ञेन कल्पन्तां मा सञ्च मे पयश्च मे प्रियश्च मे नुकामश्च मे सौमनश्च मे भगश्च मे द्रविडञ्च मे भद्रञ्च मे श्रोयश्च मे वसीयश्च मे जश्च मे जज्ञेन कल्पन्तां मा ऊर्क् च मे सुनृता च मे पयश्च मे रसश्च मे घृतञ्च मे मधु च मे शक्तिश्च मे सपीतिश्च मे कृतिश्च मे वृत्तिश्च मे जैत्रञ्च म औद्भिर्यञ्च मे जज्ञेन कल्पन्तां मा रायिश्च मे पुष्टञ्च मे पुष्टिश्च मे विभु च मे प्रभु च मे पूर्णञ्च मे पूर्णतरञ्च मे कुयवञ्च मे चित्तञ्च मे नञ्च मे छुच्च मे जज्ञेन कल्पन्तां मा दैद्यञ्च मे भूतञ्च मे वफियञ्च मे सुखञ्च मे। सुपतियञ्च मर्धञ्च मे ऋद्धिश्च मे क्लाप्तिश्च मे सुमतिश्च मे नेन कल्पन्तां मा व्रीहाश्च मे जावाश्च मे माखाश्च मे तिलाश्च मे बुद्गुराश्च मे खल्वाश्च मे प्रियाराश्च मे स्वाञ्च मे हीवारुश्च मे गोधूमा च मे मसूराश्च मे नेन कल्पन्तां मा अस्मा च मे मृत्तिका च मे गिरश्च मे पर्वताश्च मे सिकतयश्च मे वनस्पतयश्च मे हिरण्यञ्च मे स्मञ्च मे लोहञ्च मे श्रीश्च मे त्रपुश्च मे नेन कल्पन्तां मा अग्निश्च मे आपश्च मे विरुधा च म ओखदयश्च मे कृष्णापत्या च मे ग्राम्याश्च मे पशव आरण्यञ्च मे वेद्यञ्च मे भूतिश्च मे जिज्ञेन कल्पन्तां मा वसु च मे वसतिश्च मे कर्म च मे शक्तिश्च मे इत्यञ्च मे गातिश्च मे सुमतिश्च मे जिज्ञेन कल्पन्तां मा अग्निश्च म इन्द्रश्च मे सोम च म इन्द्रश्च मे सविता च म इन्द्रश्च मे सरस्वती च म इन्द्रश्च मे पूषा च म इन्द्रश्च मे बृहस्पति च म इन्द्रश्च मे जिज्ञेन कल्पन्तां मा मित्रश्च मे इन्द्रश्च मे वरुण च म इन्द्रश्च मे धाता च म इन्द्रश्च मे त्वष्टा च म इन्द्रश्च मे रुद्रं च म इन्द्रश्च मे विश्वे देवा च म इन्द्रश्च मे जिज्ञेन कल्पन्तां मा पृथिवी च मन्तारिच्छं च म इन्द्रश्च मे द्योश्च म इन्द्रश्च मे सामा च म इन्द्रश्च मे नक्षत्राणि च म इन्द्रश्च मे जिज्ञेन कल्पन्तां मा अग्गंसश्च मे रस्यश्च मे दामभ्यश्च मे हिमातिश्च मे उपागंसश्च मेन्द्रावेन्द्रवाणश्च मे मैत्रवरुणश्च मे प्रतिपस्थानश्च मे शुक्रश्च मे पन्थी च मे जिज्ञेन कल्पन्तां मा अग्र्याणश्च मे वैश्वदेवश्च मे धृतश्च मे वैश्वनरश्च मे ऐन्द्रा अग्निश्च मे वैश्वादेवश्च मे जिज्ञेन कल्पन्तां मा आत्नी च मे हरियुश्च मे वाभ्यञ्च मे तोडश्च मे कलश्च मे ग्रामाणश्च मे धीमातिश्च मे नूतञ्च मे अधवानिश्च मे व्रेधिश्च मे जिज्ञेन कल्पन्तां मा अग्निश्च मघर्मश्च मे कर्कश्च मे सूर्यश्च मे प्राणश्च मे शवश्च मे धवश्च मे पृथिवी च मन्तारिच्छं च म इन्द्रश्च मे कुल्यायश्च मे जिज्ञेन कल्पन्तां मा ऋतं च मे ऋतमश्च मे संवत्सरश्च मे अहोरात्र ऊर्वतिष्ठन्त मे जिज्ञेन कल्पन्तां मा एक च मे तिस्रश्च मे पञ्च च मे सप्त च मे नव च मे म एकादश च म एकादश च मे त्रयोदश च मे पञ्चदश च मे सप्तदश च मे नवदश च म एकविंशतिश्च म एकविंशतिश्च मे त्रयोविंशतिश्च मे जिज्ञेन कल्पन्तां मा सत्रश्च मेऽष्टौ च मे द्वादश च मे षोडश च मे विंशतिश्च मे चतुर्विंशतिश्च मे अष्टाविंशतिश्च मे द्वात्रिंशच्च मे खत्रिंशच्च मे चतुर्चत्वारिंशच्च मे जिज्ञेन कल्पन्तां मा त्र्यावी च मे द्वितीयवाट् च मे द्वितीयो हि च मे त्रिवशच्च मे तुर्जवाट् च मे तुर्जो हि च मे जिज्ञेन कल्पन्तां मा पार्थवाश्च च मा उचं च मे वेहश्च मे नड्वाश्च मे धेनुश्च मे जिज्ञेन कल्पन्तां मा वाजाय स्वाहा प्रसवाय स्वाहा याय स्वाहा क्रतवे स्वाहा पतये स्वाहा हेन मुग्धा वैनगुंसिना त्यानाय प्रजननाय त्वापाय प्रजात्वा इयन्ते राजमुद्राउजयित्वा विष्टयित्वा प्रजननान्त्वाधिपत्याय आयुर्जज्ञेन कल्पन्तां प्राणो जज्ञेन कल्पन्तां चक्षुर्जज्ञेन कल्पन्तां गुंसोत्रं जज्ञेन कल्पन्तां भाग्यं जज्ञेन कल्पन्तां अस्तोमश्च जाजुसरिक्षमच्च समच्च बृहञ्चरन्तरञ्चास्वर्देवा अगन्नमृताः अभूम प्रजापतेः अभूम वीट् स्वाहा।